श्रीगोविन्द गोविन्द गोविन्द श्रीमहाविष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्थे श्रीश्वेतवाराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे श्रीरङ्गस्य उत्तरदिक्प्रदेशे श्रीकृष्णाकावेर्योर्मध्यदेशे भगवद्भागवताचार्यसन्निधौ अस्मिन् वर्तमानव्यावहारिकचान्द्रमानेन श्रीप्रभवादिषष्ठिसंवत्सराणां मध्ये विक्रमनामसंवत्सरे उत्तरायणे शिशिरऋतौ माघमासे शुक्लपक्षे अष्टम्यां शुभतिथौ बृहस्पतिवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरणे एवं गुणविशेषणविशिष्टायाम् अस्यां शुभतिथौ भगवद्भागवताचार्यकैङ्कर्यरूपेण प्रातः सन्ध्यावन्दनं करिष्ये।